श्री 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 महालक्ष्मी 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 चतुर्विंशति चतुर्विंशति नामावली वेंकटेश वेंकटेश श्रीमहालक्ष्मीचतुर्विंशतिनामावले श्रीवेङ्कटेशमहिषीमहालक्ष्मीप्रीत्यर्धं श्रीवेङ्कटेशमहिषीमहालक्ष्मीचतुर्विंशतिनामभिः श्रीवेङ्कटेशमहिषी महालक्ष्म्यचनं करिष्ये अस्य श्री महालक्ष्मी चतुर्विंशति नाम ब्रह्म ब्रह्मऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीदेवता श्रीवेङ्कटेशमहिषीमहालक्ष्मीप्रीत्यर्दे जपे विनियोगः ध्यानम् ईशानां जगतोस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियम् वात्सल्यादिगुणोज्वलां भगवतीं वन्दे जगन्मातरम् ॐ श्रियै नमः ॐ लोकदात्र्यै नमः ॐ ब्रह्ममात्रे नमः ॐ पद्मनेत्रायै नमः ॐ पद्ममुख्यै नमः ॐ प्रसन्नमुखपद्मायै नमः ॐ पद्मकान्त्यै नमः ॐ बिल्ववनस्तायै नमः ॐ विष्णुपत्यै नमः ॐ विचित्रक्षौमधारिण्यै नमः ॐ ॐदुश्रोण्यै नमः ॐ पक्वबिल्वफलापेन तुङ्गस्तन्यै नमः ॐ सुरक्तपद्मपत्राभकरपादतलायै नमः ॐ सुभायै नमः ॐ सरत्नाङ्गदकेयोरकाञ्चीनूपुरशोभितायै नमः ॐ यक्षकर्धमसंलिप्तसर्वाङ्गायै नमः ॐ कटकोज्ज्वलायै नमः ॐ माङ्गल्याभरणैश्चित्रैर्मुक्ताहारैर्विभूषितायै नमः ॐ ताटङ्कैर्वदंसैच्चशोभमानमुकाम्बुजायै नमः ॐ पद्महस्तायै नमः ॐ हरिवल्लभायै नमः ॐग्वजस्सामरूपायै नमः ॐ विद्यायै नमः ॐ अब्धिजाय नमः एवं चतुर्विंशतिनामभिः कुर्यात् इति श्रीमहालक्ष्मीचतुर्विंशतिनामावलिः सम्पूर्णम् श्रीवेङ्कटेशमहिषी महालक्ष्मीप्रीत्यर्धं श्रीवेङ्कटेशमहिषी महालक्ष्मीचतुर्विंशतिनामभिः श्रीवेङ्कटेशमहिषी महालक्ष्म्यचनं करिष्ये अस्य मन्त्रस्य ब्रह्म ऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीदेवता श्रीवेङ्कटेशमहिषीमहालक्ष्मीप्रीत्यर्दे जपे विनियोगः ध्यानम् ईशानां जगतोस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्तिनीम् पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् ॐ श्रियै नमः ॐ लोकदात्र्यै नमः ॐ ब्रह्ममात्रे नमः ॐ पद्मनेत्रायै नमः ॐ पद्ममुख्यै नमः ॐ प्रसन्नमुखपद्मायै नमः ॐ पद्मकान्त्यै नमः ॐ बिल्ववनस्थायै नमः ॐ विष्णुपत्यै नमः ॐ विचित्रक्षौमधारिण्यै नमः ॐ ॐदुश्रोण्यै नमः ॐ पक्वबिल्वफलापेन तुङ्गस्तन्यै नमः ॐ सुरक्तपद्मपत्राभगरपादतलायै नमः ॐ सुभायै नमः ॐ सरत्नाङ्गदकेयोरकाञ्चीनूपरशोभितायै नमः ॐ यक्षकर्धमसंलिप्तसर्वाङ्गायै नमः ॐ कटकोज्ज्वलाय नमः ॐ माङ्गल्याभरणैचित्रैर्मुक्ताहारैर्विभूषितायै नमः ॐ ताटङ्क्यैर्वतंसैच्यशोभमानमकाम्बुजायै नमः ॐ पद्महस्तायै नमः ॐ हरिवल्लभायै नमः नमः ॐ विद्यायै नमः ॐ नमः एवं चतुर्विंशतिनामभिः विल्वापत्रे लक्ष्मी अर्चनं कुर्यात् सर्वाभिश्च सिद्धिर्भवति इति श्रीमहालक्ष्मीचतुर्विंशति श्रीवेङ्कटेशमहिषीमहालक्ष्मीप्रीत्यर्थम् श्रीवेङ्कटेशमहिषीमहालक्ष्मीचतुर्विंशतिनामभिः श्रीवेङ्कटेशमहिषी महालक्ष्मीयच्छनं करिष्ये अस्य श्रीमहालक्ष्मीचतुर्विंशतिनाममन्त्रस्य ब्रह्म ऋषिः अनुष्टुप् श्रीमहालक्ष्मीदेवता श्रीवेङ्कटेशमहिषी महालक्ष्मीप्रीत्यर्दे जपे विनियोगः ध्यानम् ईशानां जगतोस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् ॐ श्रियै नमः ॐ लोकधात्र्यै नमः ॐ ब्रह्ममात्रे नमः ॐ पद्मनेत्रायै नमः ॐ पद्ममुख्यै नमः ॐ प्रसन्नमुखपद्मायै नमः ॐ पद्मकान्त्यै नमः ॐ बिल्ववनस्थाय नमः ॐ विष्णुपत्यै नमः ॐ विचित्रक्षौमधारिण्यै नमः ॐ ॐदुश्रोण्यै नमः ॐ पक्वबिल्वफलापेन तुङ्गस्तन्यै नमः ॐ सुरक्तपद्मपत्राभकरपादतलायै नमः ॐ सुभायै नमः ॐ सरत्नाङ्गदकेयोरकाञ्चीनूपुरशोभितायै नमः ॐ यक्षकर्धमसंलिप्तसर्वाङ्गायै नमः ॐ कटकोज्ज्वलायै नमः ॐ माङ्गल्याभरणैचित्रैर्मुक्ताहारैर्विभूषितायै नमः ॐ ताटङ्क्यैर्वतं सैच्यशोभमानमुकाम्बुजायै नमः ॐ पद्महस्तायै नमः ॐ हरिवल्लभायै नमः ॐग्वजस्सामरूपायै नमः ॐ विद्यायै नमः ॐ अब्धिजाय नमः एवं चतुर्विंशतिनामभिः बिल्वपत्रे लक्ष्मी अर्चनं कुर्यात् सर्वाभीश्च सिद्धिर्भवति इति श्रीमहालक्ष्मीचतुर्विंशतिनामावलिः सम्पूर्णम्